हरिः ओम् श्रीगुरुभ्यो नमः। अथ श्रीमन्नारायणीयं द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महिसुरः पुरा चरन् विभो धर्मपदां गृहाश्रमे। गुरोर्गिरागाननमेत्य दृष्टवान् सुदृष्टशीलां कुलटामदाकुलाम्। स्वतः प्रशान्तोऽपि तदा कृताशयः स्वधर्ममुत्सृज्य तया समारमन्। धर्मकारी दशमी भवन् पुनः तथो भवन्नाम युते सुते रतिम्। समृत्युकाले यमराजकिङ्करान् भयङ्करां स्त्रीनभिलक्षयन् भिया पुरामनात्वत्स्मृतिवासनाबलात् जुहावनारायणनामकं सुतम्। दुराशयस्यापि तथा त्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः। अमुञ्च सम्भाष्य विकर्षतो भटान् विमुञ्चते त्यारुरुधुर्बलादमी। निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलं न्यवेदयन्। भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः। न निष्कृतिः किं विदिता भवदृशाम् इति प्रभो त्वत्पुरुषापभाषिरे। श्रुतिस्मृतिभ्या विहिता प्रदादयः पुनन्ति पापन्ननुनन्ति वासनाम्। अनन्तसेवा तु निकृन्तति त्वयि इति प्रभो त्वत्पुरुषापभाषिरे। अनेन भो जन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदगृहीणाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषापभाषिरे। नृणाम बुद्ध्यापि मुकुन्द कीर्तनं दहत्य घौघान् महिमास्य तादृश्यः अधाग्नित्रेधांसि यदौषधं गदान् इति प्रभो त्वत्पुरुषापभाषिरे। इतीरितैर्यां यपठैरपाश्रुते भवत्पटानाञ्च गणे त्रोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवत्पटैरसौ। स्वकिङ्करावेदनशङ्कितो यमः पदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या नशिशिक्षतुच्चकैः सदेव वातालयनाथ पाहि माम्। इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रयोविंशतितमं दशकम्। दक्षचरितं चित्रकेतूपाख्यानं च। प्राचेतसस्तु भगवन्नपरो हि दक्षः तस्सेवनव्यधितसर्गविवृद्धिकामः आविर्बभूविध तदा लसतष्टपाहुः तस्मै वरं ददिधताञ्च वधूमसिग्मी। तस्यात्मजास्त्वयुतमेष पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः। नैकत्रवासमृषये च मुमोच शापं भक्तोत्तमस्तृषिर्ननुग्रहमेव मेने। षष्ट्या ततो दुहितृभिः क्लौघान् दोहित्रसूनुरद्धतस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देवद्वितीयमहिमा खलु सर्वजैत्रः। प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही निरुपतिरङ्गिरसप्रभावात् लब्धैक पुत्रमधतत्
तत्र हतेल सपत्नी सङ्घैर्मुह्य तव शस्तव माययासौ तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावत् तु पर्ष्य सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चन विधो निरुपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोध लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सखि सप्तरात्रे लब्ध्वाप्यकुण्ठमदिरन् वभज भवन्तम् तस्मै मृणालधवलेन सकस्रशीर्ष्णा रूपेण बद्धनुति सिद्धकणावृतेन प्रादुर्भवन्न चिरतो निबिभिस्प्रसन्नः तत्त्वात्मतत्त्वमहमनुगृह्य तिरोदधाथ तद्भक्तमौलिरधसोऽपि च लक्षलक्षं वर्ष्णानि हर्षुलमना भुवनेषु कामं सङ्गाभयन् गुणगणन् तव सुन्दरीभिः सङ्कातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं स्वरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभङ्गमाचरीं तं शङ्करं परिहसन् नुमयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः पृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरभिभ्रममपास्य कतः पदन्ते त्वत्सेवनेन गिरिन्द्रवधोत्यतापि तान् प्रत्युतेन्द्र सुहृदो मरुतोऽभिलेभे तुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृश्यत्वमव मा पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतुपाख्यानं च त्रयोविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते